श्रीदेव्यथर्वशीर्षम्। ॐ सर्वे वै देवा देवीम् उपतस्थुः कासि त्वं महादेवीति। साब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं चाशून्यं च। अहम् आनन्द अनानन्दौ, अहं विज्ञानाविज्ञाने, अहं ब्रह्मा ब्रह्मणि, द्वे ब्रह्मणि वेदितव्ये, अहं पञ्चभूतानि, अहमखिलं जगत्, वेदोऽहमवेदोऽहम्, विद्याहमविद्याहम्, अजाहमनजाहम्, अहं रुद्रेभिर्वसुभिश्चरामि, अहमादित्यैरतविश्वदेवैः, अहं सोमं त्वष्टारं पूषणं भगं ददामि, अहं विष्णुमुरुक्रमं ब्रह्माणमुत प्रजापतिं दधामि। नमो देव्यै महादेव्यै शिवायै सततं नमः। तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टां दुर्गां देवीं शरणं प्रपद्यामहे। असुरान्नाशयित्र्यै ते नमः। देवीं वाचमजनयन्त देवास्तां विश्वरूपा पशवो वदन्ति। कालरात्रीं ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरम् सरस्वतीमदितिं दक्षदुहितरं नमामः पावनां शिवाम्। महालक्ष्म्यै च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात्। अदितिर्ह्यजनिष्टदक्षया दुहिता तव तान् देवा अन्वजायन्त भद्रा अमृतबन्धवः। कामो योनिकमला वज्रपाणिर्गुहा ह सा मातरिश्वा भ्रमिन्द्रः। पुनर्गुहा सकला मायया चापृथक् क्लेशा विश्वमातादिविद्याः। एषात्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा पापापहारिणीं देवीं भुक्तिमुक्तिप्रदायिनी अनन्तां विजयां शुद्धां शरण्यां सर्वदां शिवाम्। इदमथर्वशीर्षं योऽधीते स पञ्च अथर्वशीर्ष जपफलमाप्नोति। ॐ।